ओम श्रौत्रारहन्ति जणैर्गुण्यैर्महर्षिभिर्हृदिमन्तोष्टूयमानोऽप्यगुणोऽपि विजयतेतरां पूर्वार्धे कथितास्तुत्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते सन् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे अष्टमः पाठः गतपाठः प्रवृत्तः। अस्मिन् अष्टमे पाठे तत्र सर्वादौ सनिवन्तर्धभ्रश्चदम्भू श्रीश्रुयोर्णुभृज्ञविसनाम् इति सूत्रे अग्रे यः रुद्धधातुः पठितः तद्धातोः सन्दर्भे विशिष्टा काचित् व्यवस्था पठिता। आप्निपृधामीत् इति तत्रोक्तम्। येषाम् अचः ईत् स्यात् सनादौ सनि, येषां नाम आप्निपृधाम् इति तत्र पठितं। ततः अत्र लोपोऽभ्यासस्य इति सूत्रमग्रे अस्माभिः पठितं। सनिमीमाघूरबलव इत्यारभ्य यदुक्तं तत्र अभ्यासस्य लोपः स्यात् इति पठितं। तत्र यद्यपि सनिवन्तर्ध इति सूत्रानुसारं रुधधातोः प्रसङ्गः, तथापि आप्लु इति धातुसन्दर्भे अपि समानः एव विशेषः अस्ति इति कृत्वा तत्र तस्यापि एकं रूपम् आदौ उक्तम्। आप्तुमिच्छति ईप्सति। ज्ञपधातौ तु अग्रे विशेषः वक्ष्यते, अतः अधुना तद्विषये किमपि नोच्यमानम् अस्ति ग्रन्थकारेण। तदनन्तरं रुद्धधातुम् आदाय अर्थितुमिच्छति रपरत्वे च सति चर्त्वे च सति ईत्सति इति रूपं साधितम्। ईटः पक्षे तु अर्दिधिषति इति रूपं साधितं। सनिवन्तर्ध इत्यादिना सूत्रेण तत्र इड्विकल्पः अपि अस्माभिः दृष्टः। ततः तत्र भ्रस्जधातुः अग्रे सूत्रे पठितः। तस्य इडभावपक्षे रमागमविकल्पं पुरस्कृत्य बिभ्रज्जिषति बिभर्जिषति इति रूपद्वयम् इति इट्पक्षे। इडभावपक्षे रमागमविकल्पं पुरस्कृत्य बिभ्रक्षति बिभर्क्षति इति च रूपद्वयम् अस्माभिः पठितं। किञ्च सर्वेषु लकारेषु अन्यानि अपि रूपाणि अत्र अस्माभिः साधितानि। तदनन्तरं गते पाठे एतावत्पर्यन्तः एव विशेषः अस्माभिः पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। बिभर्जिषतीति तत्रोक्तम्। इटि रमागमपक्षे भ्रस्ज् इस इति स्थिते अकाराद् उपरि सकारात् प्राग् रेफागमे भकाराद् रेफस्य सकारस्य च निवृत्तौ भर्ज् इस इति स्थिते भर्ज् इत्यस्य द्वित्वे हलादिशेषे अभ्यासस्य इत्वे जष्ट्वे सनः षत्वे च रूपं। तदेवम् इटपक्षे रमागमतदभावाभ्यां रूपद्वयं बिभ्रक्षतीति। इडभावे किमुक्तम् इडभावे रमागमे च रूपं। तदेवम् इडभावपक्षे रमागम तदभावाभ्यां द्वे रूपे इति तत्र उक्तम्। समीचीनम्। ततः अग्रे इदानीम् अस्माभिः पठनीयं वर्तते। गते पाठे तावत् अस्माकं क्रमे एतावानेव विशेषः अत्र प्रवृत्तः अभूत्। अयम् अस्मत्क्रमे अष्टमः पाठः तत्र अस्य सन् प्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे सन् प्रकरणस्यास्य तत्र नवमः पाठः आरब्धो भवति। मुख्याधारा प्रकृते अस्माकं सनिवन्तर्धभ्रज इति सूत्रसम्बद्धा एव प्रवर्तमाना वर्तते। तत्र च
इवान्तानाम् उदाहरणानि पूर्वं दृष्टानि, ऋद्धातोः दृष्टं, भ्रश्च धातोः विशेषः दृष्टः। अधुना तावत् दम्भु इति अग्रे धातुः वर्तते, तद्विषये विशेषः उच्यमानः वर्तते। तत्र दम्भु दम्भे दभ्नोति इत्यादीनि रूपाणि पूर्वं स्वादिगणे अस्य धातोः अस्माभिः पठितानि वर्तन्ते। तत्र कश्चन विशेषः उच्यते। कथयति तत्र अग्रे व्याख्याता अपि मूले अपि दम्भ इच्छा इत्यस्ति। तत्र दम्भः इति षष्ठीविभक्तेः एकवचनं भवति, इति प्रथमान्तं भवति, च इति च अव्ययं भवति। कथयति सनिमीमा घूरफलभ इत्यतः सनि इति अच इति च अनुवर्तते। अनयोः द्वयोः अनुवर्तनम् अत्र भवति इति भावः। अग्रे कथयति चकारात् आज्ञप्रुधामीति सूत्रात् ईत् इति समुच्चीयते। सस्यार्धधातुके इत्यतः सीत्यनुवृत्तं सनोविशेषणं तदादिविधि तदाह दम्भे रच इत्यादि अभ्यासलोप इति च इति अत्र लोपोभ्यासस्य इत्यनेन इति शेषः। मूलसूत्रार्थः द्रष्टव्यः। किं दम्भेः अचः ईत् स्यात्, ईत् च। दम्भेः अचः आदेशद्वयं भवति। किम् इत् इत्यपि भवति, ईत् इत्यपि भवति। नाम एकस्मिन् पक्षे इत् भवति, अपरस्मिन् पक्षे ईत् इति भवति। कदा? सादौ सनि, नाम सकारादिः सन् यदा परतः भवति तदा। अतः अयं विषयः अनिट् पक्षे एव भवति। इट् पक्षे तु सादिः सन् परतः न लभ्यते खलु इति। तदेव व्याख्याता कथयति दिम्भ सा इति इतः पक्षे, न दम्भ इत्येतस्य अचः इदादेशपक्षे। दम्भ इत्यत्र अचकः अस्ति, दकारात् परतः विद्यमानः अकारः तत्र अच् भवति। एवं किल? अतः तस्मिन् पक्षे इदम् उच्यमानं वर्तते। इतः पक्षे तर्हि दम्भ इति भवति खलु। दम्भ सन् अकारस्य इकारः जातश्चेत् दिम्भ स इति स्थिते। कथयति इति स्थिते इक्समीपात् अनुस्वारात् अव्यवहितपरत्वाभावे अपि हलन्तात् इत्यस्य प्रवृत्तिम् उपपादयति। हलन्तात् च इत्यत्र हल् ग्रहणं जातिपरमित्युक्तं। सर्वोऽपि विषयः अयं पूर्वम् अस्माभिः चर्चितः अस्ति। एवं खलु? कथयति हल् ग्रहणं हल् जात्याक्रान्तैक अनेकव्यक्तिपरमिति प्रागुक्तमित्यर्थः। ततः किम् इत्यतः आह तेनेति मूले पश्यन्तु। तेन सनः कित्वान् न लोपः, नाम सनः कित्वमत्र भवत्येव। केन? हलन्ताच्च। तेन न लोपो न भवति। केन? अनितां हलुतः याः इत्यनेन क्षन्तव्यः। न लोपः भवति इति। यतो कित्वर्गत्वम् अपेक्षितं खलु, अतः न लोपः भवति इति। तर्हि किमवशिष्टं? दिभस इति अवशिष्टम्। एवं खलु? दिभ स इत्यवस्थायां कथयति सनिवन्तर्ध इति इडभावे इत्वे रूपम्। एवमेव तत् दिभ स इति खलु। आम्, ततः दिभ स इत्यवस्थायां तत्र धातोः द्वित्वं मानव। परन्तु ततः अपि पूर्वमत्र एकाचो बशो भषन्तस्य स्धुवोः इत्यनेन सूत्रेण दिभ नाम दकारः यः वर्तते तस्य दकारस्य स्थाने धकारः भवति इत्यपि न विस्मर्तव्यम्। एवं खलु? अतः धिप् धिब् धिब् स पुनः
अत्र लोपोऽभ्यासस्य एकः अभ्यासः तु गच्छति। धिप् स खरिच इत्यनेन भकारस्य पकारः भवति। धिप् स धिप्सा इति धातुः अत्र सिद्धः भवति। सम्यक् इति कथयति। तर्हि अस्य रूपाणि वयम् इदानीं कथयामः। लटि धिप्सति धिप्सतः धिप्सन्ति, धिप्ससि धिप्सत्थः धिप्सथ, धिप्सामि धिप्सावः धिप्सामः। कोऽर्थः? दम्भितुम् इच्छति इति भावः। एवं खलु न? दम्भं कर्तुम् इच्छति इति भावः। लटि धिप्साञ्चकार धिप्साञ्चक्रुतुः धिप्साञ्चक्रुः, धिप्साञ्चकर्थ धिप्साञ्चक्रुतुः धिप्साञ्चक्र, धिप्साञ्चकार धिप्साञ्चकर धिप्साञ्चकृव धिप्साञ्चकृम। भुविलिटि धिप्सां बभूव धिप्सां बभूवतुः धिप्सां बभूवुः, धिप्सां बभूविथ धिप्सां बभूवथुः धिप्सां बभूव, धिप्सां बभूव धिप्सां बभूविव धिप्सां बभूविम। असिलिटि धिप्सामासा धिप्सामासतुः धिप्सामासुः धिप्सामासिथ धिप्सामासथुः धिप्सामासा, धिप्सामासा धिप्सामासिव धिप्सामासिम। लुटि धिप्सिता धिप्सितारो धिप्सितारः धिप्सितासि धिप्सितास्थः धिप्सितास्थ, धिप्सितास्मि धिप्सितास्वः धिप्सितास्मः। लृटि धिप्सिष्यति धिप्सिष्यतः धिप्सिष्यन्ति धिप्सिष्यसि धिप्सिष्यथः धिप्सिष्यथ, धिप्सिष्यामि धिप्सिष्यावः धिप्सिष्यामः। लोटि धिप्सतु धिप्सतात् धिप्सतां धिप्सन्तु, धिप्स धिप्सतात् धिप्सतं धिप्सत, धिप्सानि धिप्साव धिप्साम। लङि अधिप्सत् अधिप्सताम् अधिप्सन्, अधिप्सः अधिप्सतम् अधिप्सत, अधिप्सम् अधिप्साव अधिप्साम। विधिनि धिप्सेत् धिप्सेतां धिप्सेयुः धिप्सेः धिप्सेतं धिप्सेत धिप्सेयं धिप्सेव धिप्सेम। आशीर्लिङ्गि धिप्स्यात् धिप्स्यास्तां धिप्स्यासुः धिप्स्याः धिप्स्यास्तं धिप्स्यास्त धिप्स्यासं धिप्स्यास्व धिप्स्यास्म। नुमि अधिप्सीत् अधिप्सिष्टाम् अधिप्सिषुः अधिप्सीः अधिप्सिष्टम् अधिप्सिष्टा अधिप्सिषम् अधिप्सिष्व अधिप्सिष्म। पुनः वदामि लुङि अधिप्सीत् अधिप्सिष्टाम् अधिप्सिषुः अधिप्सीः अधिप्सिष्टम् अधिप्सिष्ट अधिप्सिषम् अधिप्सिष्व अधिप्सिष्म। लृङि अधिप्सिष्यत् अधिप्सिष्यताम् अधिप्सिष्यन् अधिप्सिष्यः अधिप्सिष्यतम् अधिप्सिष्यत अधिप्सिष्यम् अधिप्सिष्याव अधिप्सिष्याम इति इमानि अत्र रूपाणि भवन्ति। अग्रे धीप्सति इत्यपि दत्तमस्ति खलु, तत्र कथयति व्याख्याता इडभावे ईत्वे च रूपम् अन्यानि कार्याणि पूर्वदेव भवन्ति। धिप्सति इत्यपि इडभावे एव, परन्तु तत्र इत्वे ईत्वमपि भवति खलु। अतः तत्र धीप्सति धीप्सतः धीप्सन्ति धीप्ससि धीप्सथः धीप्सथः धीप्सामि धीप्सावः धीप्सा। आम् ततः लिटि तत्र धीप्साञ्चकार धीप्साञ्चक्रतुः धीप्साञ्चक्रुः धीप्साञ्चकर्थ धीप्साञ्चक्रतुः धीप्साञ्चक्र, धीप्साञ्चकार धीप्साञ्चकृव धीप्साञ्चकृम। भुविलिटि धीप्सां बभूव धीप्सां बभूवतुः धीप्सां बभूवुः धीप्सां बभूविथ धीप्सां बभूवथुः धीप्सां बभूव, धीप्सां बभूव धीप्सां बभूविव धीप्सां बभूविम। असिलिटि धीप्सामास धीप्सामासतुः धीप्सामासुः धीप्सामासिथ धीप्सामासथुः धीप्सामास, धीप्सामास धीप्सामासिव धीप्सामासिम। लुटि धीप्सिता धीप्सितारौ धीप्सितारः धीप्सितासि धीप्सितास्थः धीप्सितास्थ, धीप्सितास्मि धीप्सितास्वः धीप्सितास्मः। लृटि धीप्सिष्यति धीप्सिष्यतः धीप्सिष्यन्ति धीप्सिष्यसि धीप्सिष्यथः धीप्सिष्यथ, धीप्सिष्यामि धीप्सिष्यावः धीप्सिष्यामः। लोटि धीप्सतु धीप्सतात् धीप्सतां धीप्सन्तु, धीप्स धीप्सतात् धीप्सतं धीप्सत, धीप्सानि धीप्साव धीप्साम। लङि अधीप्सत् अधीप्सताम् अधीप्सन्, अधीप्सः अधीप्सतम् अधीप्सत, अधीप्सम् अधीप्साव अधीप्साम। विधिनि धीप्सेत् धीप्सेतां धीप्सेयुः धीप्सेः धीप्सेतं धीप्सेत धीप्सेयं धीप्सेव धीप्सेम। आशीर्लिङ्गि धीप्स्यात् धीप्स्यास्तां धीप्स्यासुः धीप्स्याः धीप्स्यास्तं धीप्स्यास्त धीप्स्यासं धीप्स्यास्व धीप्स्यास्म। लुङि अधीप्सीत् अधीप्सिष्टाम् अधीप्सिषुः अधीप्सीः अधीप्सिष्टम् अधीप्सिष्ट अधीप्सिषम् अधीप्सिष्व अधीप्सिष्म। लृङि
अधीप्सिष्यत् अधीप्सिष्यताम् अधीप्सिष्यन् अधीप्सिष्यः अधीप्सिष्यतम् अधीप्सिष्यत अधीप्सिष्यम् अधीप्सिष्याव अधीप्सिष्याम इति तत्र ईतः पक्षे रूपाणि भवन्ति। इदानीम् इति तु इडभावपक्षे रूपद्वयं दृष्टम्। इदानीम् इटः पक्षे रूपं दिदिम्भिषति इति भवति, एवं खलु? तत्र व्याख्याता कथयति इटपक्षे सनो झलादित्वाभावात् अकित्वान्नलोपो नेति भावः, एवं खलु? अतः तत्र दम्भ इस, एवं खलु? दम्भदम्भ इस ददम्भ इस दिदम्भ इस दिदम्भिस षत्वं दिदम्भिषा इत्वम् ईत्वम् इत्यादिकं निमित्ताभावे सति यत्किमपि न भवति। अतः दिदम्भिष इति अत्र सन्नन्तः धातुः भवति। अतः अत्र लटि परस्मैपदपक्षे दिदम्भिषति दिदम्भिषतः दिदम्भिषन्ति दिदम्भिषसि दिदम्भिषथः दिदम्भिषथ दिदम्भिषामि दिदम्भिषावः दिदम्भिषामः लिटि दिदम्भिषाञ्चकार दिदम्भिषाञ्चक्रतुः दिदम्भिषाञ्चक्रुः दिदम्भिषाञ्चकर्थ दिदम्भिषाञ्चक्रतुः दिदम्भिषाञ्चक्र दिदम्भिषाञ्चकार दिदम्भिषाञ्चकर दिदम्भिषाञ्चक्रिव दिदम्भिषाञ्चक्रिम भुविलिटि दिदम्भिषां बभूव दिदम्भिषां बभूव तुः दिदम्भिषां बभूवुः दिदम्भिषां बभूविथ दिदम्भिषां बभूवथुः दिदम्भिषां बभूव दिदम्भिषां बभूव दिदम्भिषां बभूविव दिदम्भिषां बभूविम असिलिटि दिदम्भिषामास दिदम्भिषामासतुः दिदम्भिषामासुः दिदम्भिषामासिथ दिदम्भिषामासथुः दिदम्भिषामास दिदम्भिषामास दिदम्भिषामासिव दिदम्भिषामासिम ततः लुटि दिदम्भिषिता दिदम्भिषितारो दिदम्भिषितारः दिदम्भिषितासि दिदम्भिषितास्थः दिदम्भिषितास्थ दिदम्भिषितास्मि दिदम्भिषितास्वः दिदम्भिषितास्मः लृटि दिदम्भिषिष्यति दिदम्भिषिष्यतः दिदम्भिषिष्यन्ति दिदम्भिषिष्यसि दिदम्भिषिष्यथः दिदम्भिषिष्यथ दिदम्भिषिष्यामि दिदम्भिषिष्यावः दिदम्भिषिष्यामः लोटि दिदम्भिषतु दिदम्भिषतात् दिदम्भिषन्तु नैव दिदम्भिषतां दिदम्भिषन्तु दिदम्भिष दिदम्भिषतात् दिदम्भिषतं दिदम्भिषत दिदम्भिषाणि दिदम्भिषाव दिदम्भिषाम लङि अदिदम्भिषत् अदिदम्भिषताम् अदिदम्भिषन् अदिदम्भिषः अदिदम्भिषतम् अदिदम्भिषत अदिदम्भिषम् अदिदम्भिषाव अदिदम्भिषाम विद्लिङि दिदम्भिषेत् दिदम्भिषेतां दिदम्भिषेरन् दिदम्भिषेः दिदम्भिषेतं दिदम्भिषेत दिदम्भिषेयं दिदम्भिषेव दिदम्भिषेम आश्लिङि दिदम्भिष्यात् दिदम्भिष्यास्तां दिदम्भिष्यासुः दिदम्भिष्याः दिदम्भिष्यास्तं दिदम्भिष्यास्त दिदम्भिष्यासं दिदम्भिष्यास्व दिदम्भिष्यास्म लुङि अदिदम्भिषीत् अदिदम्भिशिष्टाम् अदिदम्भिशिशुः अदिदम्भिशिष्टाः नैव अदिदम्भिषीः अदिदम्भिशिष्टम् अदिदम्भिशिष्ट अदिदम्भिशिषम् अदिदम्भिशिष्व अदिदम्भिशिष्म लृङि अदिदम्भिशिष्यत् अदिदम्भिशिष्यत् अदिदम्भिशिष्यताम् अदिदम्भिशिष्यन् अदिदम्भिशिष्यः अदिदम्भिशिष्यतम् अदिदम्भिशिष्यत अदिदम्भिशिष्यम् अदिदम्भिशिष्याव अदिदम्भिशिष्याम इति इमानि लृङि च रूपाणि भवन्ति। समीचीनम्। अधुना कोऽयम् अत्र अग्रे अस्ति विशेषः उक्तः तद्विषये पश्यामः। अग्रे व्याख्याता तु कथयति शिश्रीषतीति तत्र सनिवन्तर्धभ्रश्च दम्भु श्री इत्यस्ति खलु अग्रे श्रियसेवायां तत्र भ्वादिगणे रूपाणि पठितानि खलु तद्विषये कथयति तत्र मूले रूपम् अस्ति खलु शिश्रीषति शिश्रयिषति तत्र व्याख्याता कथयति सनिवन्तर्ध इति इडभावे अध्यनेति दीर्घः एवं खलु षि स षी स सनः कित्वान्न गुणः एवं खलु तर्हि कथम् अग्रे प्रक्रिया
आम् एवं तत्र दीर्घे सति शी इत्यस्य द्वित्वं शी शी स हलादिशेषः शी श्री स अभ्यासः ह्रस्वः शि श्री स सकारस्य षत्वं शिशीष इति धातुः सिद्धः भवति। अस्य अयं धातुः ञत्वात् उभयपदी वर्तते, अतः उभयतः अपि रूपाणि कथयामः। आदौ लटिपरस्मैपदपक्षे शिशीषति शिशीषतः शिशीषन्ति शिशीषसि शिशीषत्थः शिशीषध्वं नैव शिशीषथ शिशीषामि शिशीषाव शिशीषामः शिशीषावः शिशीषामः। आत्मनेपदपक्षे शिशीषते शिशीषेते शिशीषन्ते शिशीषसे शिशीषेथे शिशीषध्वे शिशीषे शिशीषा वहे शिशीषामहे। लिटिपरस्मैपदपक्षे शिशीषाञ्चकार शिशीषाञ्चक्रतुः शिशीषाञ्चक्रुः शिशीषाञ्चकर्थ शिशीषाञ्चक्रतुः शिशीषाञ्चक्र शिशीषाञ्चकार शिशीषाञ्चकर शिशीषाञ्चकृप शिशीषाञ्चकृम। भुविलिटि शिश्रीषां बभूव शिश्रीषां बभूवतुः शिश्रीषां बभूवुः शिश्रीषां बभूविथ शिश्रीषां बभूवथुः शिश्रीषां बभूव शिश्रीषां बभूव शिश्रीषां बभूविव शिश्रीषां बभूविम। असिलिटि शिश्रीषामास शिश्रीषामासतुः शिश्रीषामासुः शिश्रीषामासिथ शिश्रीषामासतुः शिश्रीषामास शिश्रीषामास शिश्रीषामासिव शिश्रीषामासिम। आत्मनेपदपक्षे शिश्रीषाञ्चक्रे शिश्रीषाञ्चक्राते शिश्रीषाञ्चक्रिरे शिश्रीषाञ्चकृषे शिश्रीषाञ्चक्राथे शिश्रीषाञ्चकृड्वे शिश्रीषाञ्चक्रे शिश्रीषाञ्चकृवहे शिश्रीषाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे शिश्रीषिता शिश्रीषितारौ शिश्रीषितारः शिश्रीषितासि शिश्रीषितास्थः शिश्रीषितास्था शिश्रीषितास्मि शिश्रीषितास्वः शिश्रीषितास्मः। आत्मनेपदपक्षे शिश्रीषिता शिश्रीषितारौ शिश्रीषितारः शिश्रीषितासि नैव शिश्रीषितासे शिश्रीषितासाथे शिश्रीषिताध्वे शिश्रीषिताहे शिश्रीषितास्वहे शिश्रीषितास्महे। लृटिपरस्मैपदपक्षे शिश्रीशिष्यति शिश्रीशिष्यतः शिश्रीशिष्यन्ति शिश्रीशिष्यसि शिश्रीशिष्यथः शिश्रीशिष्यथः शिश्रीशिष्यामि शिश्रीशिष्यावः शिश्रीशिष्यामः। आत्मनेपदपक्षे शिश्रीशिष्यते शिश्रीशिष्येते शिश्रीशिष्यन्ते शिश्रीशिष्यसे शिश्रीशिष्येथे शिश्रीशिष्यध्वे शिश्रीशिष्ये शिश्रीशिष्यावहे शिश्रीशिष्यामहे। ततः लोटिपरस्मैपदपक्षे शिश्रीषतु शिश्रीषतात् शिश्रीषतां शिश्रीषन्तु शिश्रीषता शिश्रीषतात् शिश्रीषतं शिश्रीषत शिश्रीषाणि शिश्रीषाव शिश्रीषाम। ततः लुटि नैव आत्मनेपदपक्षे लोटि शिश्रीषतां शिश्रीषेतां शिश्रीषन्तां शिश्रीषस्व शिश्रीषेथां शिश्रीषध्वं शिश्रीषै शिश्रीषावहै शिश्रीषामहै। ततः लुङि क्षन्तव्यं लङि परस्मैपदपक्षे अशिश्रीषत् अशिश्रीषताम् अशिश्रीषन् अशिश्रीषः अशिश्रीषतम् अशिश्रीषत अशिश्रीषम् अशिश्रीषाव अशिश्रीषाम। आत्मनेपदपक्षे अशिश्रीषत अशिश्रीषेताम् अशिश्रीषन्त अशिश्रीषथाः अशिश्रीषेथाम् अशिश्रीषध्वम् अशिश्रीषे अशिश्रीषावहि अशिश्रीषामहि। विधिलिङि परस्मैपदपक्षे शिश्रीषेत् शिश्रीषेतां शिश्रीषेयुः शिश्रीषेः शिश्रीषेर्तं शिश्रीषेत शिश्रीषेयं शिश्रीषेयं शिश्रीषेव शिश्रीषेयं शिश्रीषेयं शिश्रीषेव शिश्रीषेम। आत्मनेपदपक्षे शिश्रीषेत शिश्रीषेयातां शिश्रीषेरन्
शिश्रीषयथाः शिश्रीषयाथां शिश्रीषयध्वं शिश्रीषयया शिश्रीषेवहि शिश्रीषेमहि। ततः अग्रे आशीलिङ्गे परस्मैपदपक्षे शिश्रीष्यात् शिश्रीष्यास्तां शिश्रीष्यासुः शिश्रीष्याः शिश्रीष्यास्तं शिश्रीष्यास्त शिश्रीष्यासं शिश्रीष्यास्व शिश्रीष्यास्म। आत्मनेपदपक्षे शिश्रीशिशीष्ट शिश्रीशिशीयास्तां शिश्रीशिशीरन् शिश्रीशिशीष्ठाः शिश्रीशिशीयास्तां शिश्रीशिशीढ्वं शिश्रीशिशीय शिश्रीशिशीवहि शिश्रीशिशीमहि। लुङि परस्मैपदपक्षे अशिश्रीषीत् अशिश्रीशिष्टाम् अशिश्रीशिशुः अशिश्रीषीः अशिश्रीशिष्टम् अशिश्रीशिष्ट अशिश्रीशिषम् अशिश्रीशिष्व अशिश्रीशिष्म। आत्मनेपदपक्षे अशिश्रीशिष्ट अशिश्रीशिषाताम् अशिश्रीशिषत अशिश्रीशिष्ठाः अशिश्रीशिषाथाम् अशिश्रीशिष्ठम् अशिश्रीशिषि अशिश्रीशिष्वहि अशिश्रीशिष्महि। लृङि परस्मैपदपक्षे अशिश्रीशिष्यत् अशिश्रीशिष्यताम् अशिश्रीशिष्यन् अशिश्रीशिष्यः अशिश्रीशिष्यतम् अशिश्रीशिष्यत अशिश्रीशिष्यम् अशिश्रीशिष्याव अशिश्रीशिष्याम। आत्मनेपदपक्षे अशिश्रीशिष्यत अशिश्रीशिष्येताम् अशिश्रीशिष्यन्त अशिश्रीशिष्यथाः अशिश्रीशिष्येथाम् अशिश्रीशिष्यध्वम् अशिश्रीशिष्ये अशिश्रीशिष्यावहि अशिश्रीशिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। अग्रे इटः पक्षे अपि अस्ति खलु रूपं मूले दत्तं शिश्रयिषति। व्याख्याता कथयति इटपक्षे आह शिश्रयिषति इति कथयति अझलादित्वान्न कित्वं नाप्यध्यनेति दीर्घः इति भावः। एवं खलु श्री सन् इट् भवति सनिमन्तर्ध इत्यादिना श्री इसा। एवं खलु तत्र धातोः गुणः अयादेशः शिश्रय इस शिश्रयिष इति अत्र धातुः सन्नन्तः सिद्धः भवति। अस्य लटि परस्मैपदपक्षे तत्र आम् शिश्रयिषति शिश्रयिषतः शिश्रयिषन्ति शिश्रयिषसि शिश्रयिषथः शिश्रयिषथः शिश्रयिषामि शिश्रयिषावः शिश्रयिषामः। आत्मनेपदपक्षे शिश्रयिषते शिश्रयिषेते शिश्रयिषन्ते शिश्रयिषसे शिश्रयिषेथे शिश्रयिषध्वे शिश्रयिषे शिश्रयिषावहे शिश्रयिषामहे। लिटि परस्मैपदपक्षे शिश्रयिषाञ्चकार शिश्रयिषाञ्चक्रतुः शिश्रयिषाञ्चक्रुः शिश्रयिषाञ्चकर्थ शिश्रयिषाञ्चक्रतुः शिश्रयिषाञ्चक्र शिश्रयिषाञ्चकार शिश्रयिषाञ्चकर शिश्रयिषाञ्चक्रिव शिश्रयिषाञ्चक्रिम। ततः अग्रे भुवि लिटि शिश्रयिषां बभूव शिश्रयिषां बभूवतुः शिश्रयिषां बभूवुः शिश्रयिषां बभूविथ शिश्रयिषां बभूवथुः शिश्रयिषां बभूव शिश्रयिषां बभूव शिश्रयिषां बभूविव शिश्रयिषां भूविम। असिलिटि शिश्रयिषामास शिश्रयिषामासतुः शिश्रयिषामासुः शिश्रयिषामासिथ शिश्रयिषामासथुः शिश्रयिषामास शिश्रयिषामास शिश्रयिषामासिव शिश्रयिषामासिम। ततः आत्मनेपदपक्षे शिश्रयिषां चक्रे शिश्रयिषां चक्राते शिश्रयिषां चक्रिर शिश्रयिषां चक्रिषे शिश्रयिषां चक्राथे शिश्रयिषां चक्रिध्वे शिश्रयिषां चक्रे शिश्रयिषां चक्रिवहे शिश्रयिषां चक्रिमहे। लुटि परस्मैपदपक्षे शिश्रयिषिता शिश्रयिषितारौ शिश्रयिषितारः
शिश्रयिषितासि शिश्रयिषितास्थः शिश्रयिषितास्थ शिश्रयिषितास्मि शिश्रयिषितास्वः शिश्रयिषितास्मः आत्मनेपदपक्षे शिश्रयिषिता शिश्रयिषितारौ शिश्रयिषितारः शिश्रयिषितासे शिश्रयिषितासाथे शिश्रयिषिताद्वे शिश्रयिषिताहे शिश्रयिषितास्वहे शिश्रयिषितास्महे ततः लृटि परस्मैपदपक्षे शिश्रयिष्यति शिश्रयिष्यतः शिश्रयिष्यन्ति शिश्रयिष्यसि शिश्रयिष्यथः शिश्रयिष्यथ शिश्रयिष्यामि शिश्रयिष्यावः शिश्रयिष्यामः आत्मनेपदपक्षे शिश्रयिशिष्यते शिश्रयिशिष्येते शिश्रयिशिष्यन्ते शिश्रयिशिष्यसे शिशिश्रयिशिष्येथे शिश्रयिशिष्येथे शिश्रयिषिध्वे शिश्रयिशिष्ये शिश्रयिशिष्यावहे शिश्रयिशिष्यामहे लोटि परस्मैपदपक्षे शिश्रयिषतु शिश्रयिषतात् शिश्रयिषतां शिश्रयिषन्तु शिश्रयिष शिश्रयिषतात् शिश्रयिषतं शिश्रयिषता शिश्रयिषाणि शिश्रयिषाव शिश्रयिषाम आत्मनेपदपक्षे शिश्रयिषतां शिश्रयिषयतां शिश्रयिषन्तां शिश्रयिषस्व शिश्रयिषयथां शिश्रयिषध्वं शिश्रयिषै शिश्रयिषावहै शिश्रयिषामहै ततः लङि परस्मैपदपक्षे अशिश्रयिषत् अशिश्रयिषताम् अशिश्रयिषन् अशिश्रयिषः अशिश्रयिषतम् अशिश्रयिषत अशिश्रयिषन् अशिश्रयिषाव अशिश्रयिषाम आत्मनेपदपक्षे अशिश्रयिषत अशिश्रयिषेताम् अशिश्रयिषन्त अशिश्रयिषथाः अशिश्रयिषेथाम् अशिश्रयिषध्वम् अशिश्रयिषे अशिश्रयिषावहि अशिश्रयिषामहि विद्रिङि परस्मैपदपक्षे शिश्रयिषेत् शिश्रयिषेतां शिश्रयिषेयुः शिश्रयिषेः शिश्रयिषेतं शिश्रयिषेत शिश्रयिषेयं शिश्रयिषेव शिश्रयिषेम तदनन्तरम् आत्मनेपदपक्षे शिश्रयिषेत शिश्रयिषेतां शिश्रयिषेयुः शिश्रयिषेः शिश्रयिषेतं नैव पुनः पठामि पुनः वदामि शिश्रयिषेत शिश्रयिषेयातां शिश्रयिषेरन् शिश्रयिषेथाः शिश्रयिषेयाथां शिश्रयिषेध्वं शिश्रयिषेय शिश्रयिषेवहि शिश्रयिषेमहि इति एवं रूपाणि भवन्ति ततः आशीर्लिङ्गि परस्मैपदपक्षे शिश्रयिष्यात् शिश्रयिष्यास्तां शिश्रयिष्यासुः शिश्रयिष्याः शिश्रयिष्यास्तं शिश्रयिष्यास्ता शिश्रयिष्यासं शिश्रयिष्यास्व शिश्रयिष्यास्म आत्मनेपदपक्षे शिश्रयिषीष्ट शिश्रयिषीषियास्तां शिश्रयिषीषिरन् शिश्रयिषीषीष्ठाः शिश्रयिषीषियास्तां शिश्रयिषीषीढ्वं शिश्रयिषीषीय शिश्रयिषीषीवहि शिश्रयिषीषीमहि ततः लुङि परस्मैपदपक्षे अशिश्रयिषीत् अशिश्रयिषीयास् नैव अशिश्रयिषीत् अशिश्रयिशिष्टाम् अशिश्रयिशिशुः अशिश्रयिषीः अशिश्रयिशिष्टम् अशिश्रयिशिष्ट अशिश्रयिशिशम् अशिश्रयिशिष्व अशिश्रयिशिष्म आत्मनेपदपक्षे अशिश्रयिशिष्टा अशिश्रयिषियास्ताम् अशिश्रयिशिष्ट अशिश्रयिशिषाताम् अशिश्रयिशिषत अशिश्रयिशिष्ठाः अशिश्रयिषियास्थाम् अशिश्रयिषिड्वम् अशिश्रयिषिय अशिश्रयिशिषि अशिश्रयिशिष्वहि अशिश्रयिशिष्महि लृङि परस्मैपदपक्षे अशिश्रयिशिष्यत् अशिश्रयिशिष्यताम् अशिश्रयिशिष्यन् अशिश्रयिशिष्यः अशिश्रयिशिष्यतम् अशिश्रयिशिष्यत अशिश्रयिशिष्यम् अशिश्रयिशिष्याव अशिश्रयिशिष्याम आत्मनेपदपक्षे अशिश्रयिशिष्यत अशिश्रयिशिष्येताम् अशिश्रयिशिष्यन्त अशिश्रयिशिष्यथाः अशिश्रयिशिष्येथाम् अशिश्रयिशिष्यध्वम् अशिश्रयिशिष्ये अशिश्रयिशिष्या वहि अशिश्रयिशिष्यामहि
इति इमानि अत्र रूपाणि भवन्ति। ततः एतावान् विशेषः श्रीधातोः विषये भवति। अग्रे वयं सूत्रे धातुं पश्यामः। सृ इति सनिमन्तर्धभ्रश्च दम्भुषु सृ सूत्रे नाम मुख्यधारापन्ने सूत्रे इड् विकल्पा नाम सनिपरतः इड् विकल्पाख्ये सूत्रे विकल्पविधायके सूत्रे कथयति व्याख्याता सृधातोः सनि ऋकारस्य उत्वविधिं स्मारयति उदोष्ठ्येति इति खलु ऋकारस्य उत्वं भवति इति उदोष्ठ्यपूर्वस्य सुस्वूर्षति कथयति सनिमन्तर्ध इति इडभावे ऋकारस्य अज्झनगमां सनि इति दीर्घे कृते का स्थितिः जायते सृ अपि च अयं धातुः सृ शब्दोपतापयोः भ्वादिगणे अस्माभिः पठितः वर्तते स्वरति स्वरतः स्वरन्ति इत्यादीनि रूपाणि तत्र पठितानि आसन्। अतः अत्र दीर्घः भवति किं भवति सृ स अध्यनगमां ध्वनि इति दीर्घे सति सृ स इति अवस्थायां कथयति उत्वं भवति रपरत्वे सूर् किं जायते सूर् वा सूर् स कथयति उपधायाञ्च इति दीर्घ इति भावः सूर् स एवं खलु तर्हि तत्र सूर् स सुसूर स अभ्यासहरस्व सुसूर स षत्वं नाम सनः सकारस्य षत्वं सुसूर्ष इति भवति समीचीनम् इति इडभावपक्षे रूपाणि अत्र वदामः। आं तत्र लटि अयं तु परस्मैपदी अतः सन्न्यतः इति नियमेन परस्मैपदरूपाणि एव अत्र द्रष्टव्यानि। सुस्वूर्षति सुस्वूर्षतः सुस्वूर्षन्ति सुस्वूर्षसि सुस्वूर्षथः सुस्वूर्षथ सुस्वूर्षामि सुस्वूर्षावः सुस्वूर्षामः। लिटि सुस्वूर्षाञ्चकार सुस्वूर्षाञ्चक्रतुः सुस्वूर्षाञ्चक्रुः सुस्वूर्षाञ्चकर्थ सुस्वूर्षाञ्चक्रतुः सुस्वूर्षाञ्चक्र सुस्वूर्षाञ्चकार सुस्वूर्षाञ्चकर सुस्वूर्षाञ्चकृव सुस्वूर्षाञ्चकृम भुविलिटि सुस्वूर्षां बभूव सुस्वूर्षां बभूवतुः सुस्वूर्षां बभूवुः सुस्वूर्षां बभूविथ सुस्वूर्षां बभूवथुः सुस्वूर्षां बभूव सुस्वूर्षां बभूव सुस्वूर्षां बभूविव सुस्वूर्षां बभूविम असिलिटि सुस्वूर्षामास सुस्वूर्षामासतुः सुस्वूर्षामासुः सुस्वूर्षामासिथ सुस्वूर्षामासतुः सुस्वूर्षामास सुस्वूर्षामास सुस्वूर्षामासिव सुस्वूर्षामासिम लुटि सुस्वूर्षिता सुस्वूर्षितारु सुस्वूर्षितारः सुस्वूर्षितासि सुस्वूर्षितास्थः सुस्वूर्षितास्थः सुस्वूर्षितास्मि सुस्वूर्षितास्वः सुस्वूर्षितास्मः लृटि सुस्वूर्षिष्यति सुस्वूर्षिष्यतः सुस्वूर्षिष्यन्ति सुस्वूर्षिष्यसि सुस्वूर्षिष्यथः सुस्वूर्षिष्यथ सुस्वूर्षिष्यामि सुस्वूर्षिष्यावः सुस्वूर्षिष्यामः लोटि सुस्वूर्षतु सुस्वूर्षतात् सुस्वूर्षतां सुस्वूर्षन्तु सुस्वूर्षा सुस्वूर्षतात् सुस्वूर्षतं सुस्वूर्षता सुस्वूर्षाणि सुस्वूर्षाव सुस्वूर्षाम लङि असुस्वूर्षत् असुस्वूर्षताम् असुस्वूर्षन् असुस्वूर्षः असुस्वूर्षतम् असुस्वूर्षता असुस्वूर्षम् असुस्वूर्षाव असुस्वूर्षाम विधिलिङि सुस्वूर्षेत् सुस्वूर्षेतां सुस्वूर्षेयुः सुस्वूर्षेः सुस्वूर्षेतं सुस्वूर्षेता सुस्वूर्षेयं सुस्वूर्षेव सुस्वूर्षेम आशीर्लिङि सुस्वूर्ष्यात् सुस्वूर्ष्यास्तां सुस्वूर्ष्यासुः सुस्वूर्ष्याः सुस्वूर्ष्यास्तं सुस्वूर्ष्यास्ता सुस्वूर्ष्यासं सुस्वूर्ष्यास्व सुस्वूर्ष्यास्म लुङि असुस्वूर्षीत् असुस्वूर्षिष्टाम् असुस्वूर्षिषुः असुस्वूर्षीः असुस्वूर्षिष्टम् असुस्वूर्षिष्ट
असुसूर्षिषम् असुसूर्षिष्व असुसूर्षिष्म लृङि असुसूर्षिष्यत् असुसूर्षिष्यताम् असुसूर्षिष्यन् असुसूर्षिष्यः असुसूर्षिष्यतम् असुसूर्षिष्यता असुसूर्षिष्यम् असुसूर्षिष्याव असुसूर्षिष्याम इति इमानि अत्र रूपाणि भवन्ति। इमानि तु इडभावपक्षरूपाणि उक्तानि। इटपक्षे रूपं मूले दत्तमस्ति सिस्वरिषति। तत्र कथयति व्याख्याता सुरु इत्यस्य द्वित्वे सुरु एवं खलु। ततः व्याख्याता अग्रे कथयति उदरत्वे दोषः जातः अस्ति। उरत् इत्यस्य उदरं जातम्, उदरं कृतवान्। प्रायः व्याख्यातुः बुभुक्षा स्यात् वा अत्र, अतः उदरं स्मृतं स्यात्। एवमेव हासाय उच्यते। सुरु इत्यस्य द्वित्वे उरदत्वे इति वक्तव्यम्। इत्त्वमिति भावः। सम्यक्। नाम स्विर् इति सुर स्विर न सुर न स्विर् इति जायते, एवं खलु। ततः स्विर् एवं खलु। नाम इटः पक्षे खलु एषा व्यवस्था। तद्धातोः द्वित्वम् अस्तु, द्वित्वमादौ कुर्मः चेदपि सृ इसा एवमेव द्वित्वमेव आदौ। तदनन्तरम् अभ्यास उर्दत्वं सर सृ एवं खलु। हलादिशेषः स सृ अभ्यास इत्त्वं सिसृ अभ्यासात् उत्तरखण्डस्य ऋवर्णस्य गुणः रपरस्सन् स स्वर् एवं खलु। एवं किल। ततः षत्वे सति सिस्वरिष इति धातुः सिद्धः भवति। एवं किल। ततः लिटि क्षन्तव्यं लटि रूपाणि सिस्वरिषति सिस्वरिषतः सिस्वरिषन्ति सिस्वरिषसि सिस्वरिषथः सिस्वरिषथ सिस्वरिषामि सिस्वरिषावः सिस्वरिषामः। लिटि क्रीं लिटि सिस्वरिषान् चकार सिस्वरिषान् चक्रतुः सिस्वरिषान् चक्रुः सिस्वरिषान् चकर्थ सिस्वरिषान् चक्रतुः सिस्वरिषान् चक्र सिस्वरिषान् चकार सिस्वरिषान् चकर सिस्वरिषान् चक्रिव सिस्वरिषान् चक्रिं। भूलिटि सिस्वरिषां बभूव सिस्वरिषां बभूवतुः सिस्वरिषां बभूवुः सिस्वरिषां बभूविथ सिस्वरिषां बभूवतुः सिस्वरिषां बभूव सिस्वरिषां बभूव सिस्वरिषां बभूविव सिस्वरिषां बभूविम। असिलिटि सिस्वरिषामास सिस्वरिषामासतुः सिस्वरिषामासुः सिस्वरिषामासिथ सिस्वरिषामासतुः सिस्वरिषामास सिस्वरिषामास सिस्वरिषामासिव सिस्वरिषामासिम। ततः लुटि सिस्वरिषिता सिस्वरिषितारो सिस्वरिषितारः सिस्वरिषितासि सिस्वरिषितास्तः सिस्वरिषितास्था सिस्वरिषितास्मि सिस्वरिषितास्वः सिस्वरिषितास्मः। लृटि सिस्वरिषिष्यति सिस्वरिषिष्यतः सिस्वरिषिष्यन्ति सिस्वरिषिष्यसि सिस्वरिषिष्यथः सिस्वरिषिष्यथा सिस्वरिषिष्यामि सिस्वरिषिष्यावः सिस्वरिषिष्यामः। लोटि सिस्वरिषतु सिस्वरिषतात् सिस्वरिषतां सिस्वरिषन्तु सिस्वरिष सिस्वरिषतात् सिस्वरिषतं सिस्वरिषत सिस्वरिषाणि सिस्वरिषाव सिस्वरिषाम। लङि असिस्वरिषत् असिस्वरिषताम् असिस्वरिषन् असिस्वरिषः असिस्वरिषतम् असिस्वरिषता असिस्वरिषम् असिस्वरिषाव असिस्वरिषाम। विधिलिङि सिस्वरिषयत् सिस्वरिषयतां सिस्वरिषययुः सिस्वरिषयः सिस्वरिषयतं सिस्वरिषयता सिस्वरिषेयं सिस्वरिषेव सिस्वरिषेम। आशीर्लिङि सिस्वरिष्यात् सिस्वरिष्यास्तां सिस्वरिष्यासुः सिस्वरिष्याः सिस्वरिष्यास्तं सिस्वरिष्यास्ता सिस्वरिष्यासं सिस्वरिष्यास्व सिस्वरिष्यास्म। लुङि
असिस्वरीषीत् असिस्वरिशिष्टाम् असिस्वरिशिशुः असिस्वरिषीः असिस्वरिशिष्टम् असिस्वरिशिष्टा असिस्वरिशिषम् असिस्वरिशिष्व असिस्वरिशिष्म लृङि असिस्वरिशिष्यत् असिस्वरिशिष्यताम् असिस्वरिशिष्यन् असिस्वरिशिष्यः असिस्वरिशिष्यतम् असिस्वरिशिष्यता असिस्वरिशिष्यम् असिस्वरिशिष्या वा असिस्वरिशिष्यामा इति इमानि अत्र रूपाणि भवन्ति। अग्रे सनिमन्तर्धभ्रश्चदम्भुश्रुश्रु यु युमिश्रणामिश्रणयोः मिश्रणे अमिश्रणे इति धातुः पूर्वं पठितः खलु, तस्य रूपाणि इदानीं पठनीयानि। आदादिकः प्रायः यौति इति रूपाणि तत्र साधितानि खलु, इत्यादीनि रूपाणि साधितानि खलु। अतः तत्र इटः अभावपक्षे रूपं मूले उक्तं वर्तते। किं युयूषति, व्याख्याता कथयति सनिमन्तर्ध इति इडभावे अध्यनगमां सनि इति दीर्घः। एवं खलु यु स युयुस अभ्यासः ह्रस्वः युयुस युयूस षत्वं युयूष रूपाणि वदामः। लटि युयूषति युयूषतः युयूषन्ति युयूषसि युयूषथः युयूषथ युयूषामि युयूषावः युयूषामः लिटि क्रीलिटि युयूषाञ्चकार युयूषाञ्चक्रतुः युयूषाञ्चक्रुः युयूषाञ्चकर्थ युयूषाञ्चक्रतुः युयूषाञ्चक्र युयूषाञ्चकार युयूषाञ्चकर युयूषाञ्चकृप युयूषाञ्चकृम भुविलिटि युयूषां बभूव युयूषां बभूवतुः युयूषां बभूवुः युयूषां बभूविथ युयूषां बभूवथुः युयूषां बभूव युयूषां बभूव युयूषां बभूविव युयूषां बभूविम असिलिटि युयूषामास युयूषामासतुः युयूषामासुः युयूषामासिथ युयूषामासथुः युयूषामास युयूषामास युयूषामासिव युयूषामासिम लुटि युयूषिता युयूषितारौ युयूषितारः युयूषितासि युयूषितास्थः युयूषितास्थ युयूषितास्मि युयूषितास्वः युयूषितास्मः लृटि युयूषिष्यति युयूषिष्यतः युयूषिष्यन्ति युयूषिष्यसि युयूषिष्यथः युयूषिष्यथ युयूषिष्यामि युयूषिष्यावः युयूषिष्यामः लोटि युयूषतु युयूषतात् युयूषतां युयूषन्तु युयूष युयूषतात् युयूषतां युयूष युयूषतात् युयूषतं युयूषत युयूषाणि युयूषाव युयूषाम लङि अयुयूषत् अयुयूषताम् अयुयूषन् अयुयूषः अयुयूषतम् अयुयूषत अयुयूषम् अयुयूषाव अयुयूषाम विधिनि युयूषेत् युयूषेतां युयूषेयुः युयूषेः युयूषेतं युयूषेत युयूषेयं युयूषेव युयूषेम आशिलिङि युयूष्यात् युयूष्यास्तां युयूष्यासुः युयूष्याः युयूष्यास्तं युयूष्यास्त युयूष्यासं युयूष्यास्व युयूष्यास्म लुङि अयुयूषीत् अयुयूषिष्टाम् अयुयूषिषुः अयुयूषीः अयुयूषिष्टम् अयुयूषिष्ट अयुयूषिषम् अयुयूषिष्व अयुयूषिष्म लृङि अयुयूषिष्यत् अयुयूषिष्यताम् अयुयूषिष्यन् अयुयूषिष्यः अयुयूषिष्यतम् अयुयूषिष्यत अयुयूषिष्यम् अयुयूषिष्याव अयुयूषिष्याम समीचीनम्। अग्रे कथयति यीयविशति, तत्र व्याख्याता कथयति यीयविशति इति इटपक्षे द्विर्वचने ची इति गुणनिषेधातु यु इत्यस्य द्वित्वे ओः पुञ्जपरे इति इत्वम् इति भावः। एवं किल तत्र यु स भवति इडागमः सनिमन्तर्ध इत्यनेन यु इस द्विर्वचने च इत्यनेन गुणनिषेधः भवति, अतः यु इत्येतस्य द्वित्वं भवति यु यु इस। ओह् पुञ्जपरे इत्यनेन अभ्यास उकारस्य इकारः भवति यि यु इस यियु तन्नाम धातोः गुणः भवति यियो इस अवादेशे युयविस षत्वे युयविष इति धातुः सन्नन्तः इटपक्षे अत्र सिद्धो भवति। अस्य रूपाणि वदामः। लटि युयविशति युयविशतः युयविशन्ति युयविशसि युयविशत्थः युयविशथ युयविशामि युयविशावः युयविशामः
लिटि यूयविषाञ्चकार यूयविषाञ्चक्रतुः यूयविषाञ्चक्रुः यूयविषाञ्चकर्थ यूयविषाञ्चक्रतुः यूयविषाञ्चक्र यूयविषाञ्चकार यूयविषाञ्चकर यूयविषाञ्चकृव यूयविषाञ्चकृम भुवि यूयविषां बभूव यूयविषां बभूवतुः यूयविषां बभूवुः यूयविषां बभूविथ यूयविषां बभूवथुः यूयविषां बभूव यूयविषां बभूव यूयविषां बभूविव यूयविषां बभूविम असिलिटि यूयविषामास यूयविषामासतुः यूयविषामास यूयविषामासिथ यूयविषामासतुः यूयविषामास यूयविषामास यूयविषामासिव यूयविषामासिम ततः लुटि यूयविषिता यूयविषितारौ यूयविषितारः यूयविषितासि यूयविषितास्थः यूयविषितास्थ यूयविषितास्मि यूयविषितास्वः यूयविषितास्मः लृटि यूयविशिष्यति यूयविशिष्यतः यूयविशिष्यन्ति यूयविशिष्यसि यूयविशिष्यथः यूयविशिष्यथ यूयविशिष्यामि यूयविशिष्यावः यूयविशिष्यामः लोटि यूयविषतु यूयविषतात् यूयविषतां यूयविषन्तु यूयविष यूयविषतात् यूयविषतं यूयविषत यूयविषाणि यूयविषाव यूयविषाम लङि अयूयविषत् अयूयविषताम् अयूयविषन् अयूयविषः अयूयविषतम् अयूयविषत अयूयविषम् अयूयविषाव अयूयविषाम विधिलिङि यूयविषयत् यूयविषयतां यूयविषययुः यूयविषयः यूयविषयतं यूयविषयत यूयविषेयं यूयविषयव यूयविषेम आशिलिङि यूयविष्यात् यूयविष्यास्तां यूयविष्यासुः यूयविष्याः यूयविष्यास्तं यूयविष्यास्ता यूयविष्यासं यूयविष्यास्व यूयविष्यास्म लुङि अयूयविषीत् अयूयविशिष्टाम् अयूयविशिष्टः अयूयविशिषुः बहुवचने मध्यमपुरुषे अयूयविषीः अयूयविशिष्टम् अयूयविशिष्ट अयूयविषम् अयूयविशिष्यम् अयूयविशिष्व अयूयविशिष्म लृङि अयूयविशिष्यत नैव अयूयविशिष्यत् अयूयविशिष्यताम् अयूयविशिष्यन् एवं खलु अयूयविशिष्यः अयूयविशिष्यतम् अयूयविशिष्यत अयूयविशिष्यतम् अयूयविशिष्यत् उत्तमपुरुषे अयूयविशिष्यम् अयूयविशिष्याव अयूयविशिष्याम इति इमानि रूपाणि एवं खलु इदमग्रे सनिवन्तर्धभ्रश्च दम्भुशिस्रु यु ऊर्णु ऊर्ण ऊर्णु भर् ज्ञपि इति एतेषां त्रयाणां धातूनाम् इतोपि अग्रे अस्माभिः विशेषः द्रष्टव्यः वर्तते तत्र कथयति ऊर्णुषति कथयति अत्र मूलतः धातुः कः भवति ऊर्णुञ् ऊर्णुञ् आच्छादने इति धातुः कश्चन पूर्वं पठितः खलु तस्य धातोः इमानि रूपाणि भवन्ति तत्र स्वादिगणे अयं धातुः पठितः एवं किल नैव अदादिगणे पठितः ऊर्णौत् इत्यादीनि रूपाणि तत्र अस्माभिः दृष्टानि अस्तु ऊर्णुञ् इत्येतस्य ऊर्णु इति अवशिष्यते एवं किल तत्र ऊर्णुनूषति इति रूपं यद् दत्तमस्ति आदौ तस्य रूपस्य अस्माभिः सिद्धिः कर्तव्या वर्तते कथयति इडभावपक्षे नन्द्राः संयोगादयः इति रेफं वर्जयित्वा नुस इत्यस्य द्वित्वे उ नुस नुस स अध्यनगमां सनीति दीर्घः एवं खलु तत्र अज्हनगमाम् इति खलु उच्यते तर्हि एतेन उच्यते नाम इडभावे नन्द्रासंयोगादिति रेफं वर्जित्वा नुस इत्यस्य द्वित्वे नुस इत्यस्य यदि द्वित्वं क्रियेत तर्हि प्रकृतेः अध्यनगमांसनि इति कथं प्रवर्तेत इति पश्यामः चिन्तयामः यतः
अज्झनगमाम् इत्यनेन किमुक्तम् अजन्तानां हन्तेः अजादेशगमेश्च दीर्घः स्यात् झलादौ सनि नाम अजन्ताः धातवः तत्र अपेक्षिताः वर्तन्ते इत्यपि स्मर्तव्यं वा न वा ऊर्णुञ् इति नाम ञकारस्य इतसंज्ञानन्तरम् ऊर्णु इति धातुः अजन्त एव अस्ति खलु अस्तु व्याख्यातुः मतानुसारं गच्छामः कथयति नुस् इत्यस्य द्वित्वका स्थितिः जाता उ नुस् नुस् अ एवं खलु हलादिशेषः उ नु नुस् अ रेफा अपि अस्ति खलु तस्य तु द्वित्वं न भवति अतः ऊर् नुस् नुस् अ कथयति इको झल् इति सनः कित्वान्न गुणः व्याख्यात्रा यदुक्तं खलु नुस इति तत्र नुस इति न नुस् इति सनः अकारः तु तथैव तिष्ठति अग्रे तत्र अवधानं कृतमस्ति अतः तत्र स् इति हल्त्वेन स्वीकर्तव्यः यत्र व्याख्यात्रा उक्तं रेफं वर्जयित्वा नुस इत्यस्य नाम नुस् इत्यस्य इति वक्तव्यम् एवं खलु तर्हि दीर्घः सम्पन्नः तर्हि का स्थितिः जाता उ ऊर् नु नूस् अ एवं खलु ऊर्नुनूस इति जातं षत्वम् ऊर्नुनूष इति व्याख्याता कथयति इको झल् इति सनः कित्वात् न गुणः इति एवं खलु तत्र इको झल् इति सूत्रम् अस्माभिः पूर्वं पठितं खलु इगन्तात् झलादिः सन् कित् स्यात् वा न वा तर्हि इगन्तात् परतः एव खलु अत्र झलादिः सन् वर्तते कित् भवति अतः गुणः न भवति इति उच्यते नु इत्येतस्य इति भावः एवं खलु अतः किं रूपं नाम कः धातुः सम्पन्नः ऊर्णुनूष इति धातुः अस्माकं पक्षे सम्पन्नः वर्तते अतः ऊर्णुनूष इत्येतस्मिन् पक्षे अत्र रूपाणि आदौ वयं वदामः ततः अग्रे कोऽयं विशेषः अस्ति उच्यमानः तं विशेषं वयं पश्यामः एवं किल अपि च अवधेयः अंशः एषः ऊर्णुय इति धातुः इञ् वर्तते अतः उभयपदिनः पदिनी अत्र रूपाणि अवगन्तव्यानि इत्यपि अस्ति समीचीनं तर्हि ऊर्णुनूषति इति अस्ति खलु अस्य एव तत्र पक्षद्वये रूपाणि कथयामः नाम आदौ परस्मैपदपक्षे लटि रूपाणि कथयामः ऊर्णुनूषति ऊर्णुनूषतः ऊर्णुनूषन्ति ऊर्णुनूषसि ऊर्णुनूषथः ऊर्णुनूषथ ऊर्णुनूषामि ऊर्णुनूषावः ऊर्णुनूषामः लिटि परस्मैपदपक्षे ऊर्णुनूषाञ्चकार ऊर्णुनूषाञ्चक्रतुः ऊर्णुनूषाञ्चक्रुः ऊर्णुनूषान् नैव तत्र मया लटि आत्मनेपदपक्षे अपि रूपाणि वक्तव्यानि खलु ऊर्णुनूषते ऊर्णुनूषाते ऊर्णुनूषन्ते ऊर्णुनूषसे ऊर्णुनूषाथे ऊर्णुनूषध्वे ऊर्णुनूषे ऊर्णुनूषावहे ऊर्णुनूषामहे ततः लिटि परस्मैपदपक्षे ऊर्णुनूषाञ्चकार ऊर्णुनूषाञ्चक्रतुः ऊर्णुनूषाञ्चक्रुः ऊर्णुनूषाञ्चकरथ ऊर्णुनूषाञ्चक्रतुः ऊर्णुनूषाञ्चक्र ऊर्णुनूषाञ्चकार ऊर्णुनूषाञ्चकर ऊर्णुनूषाञ्चकृव ऊर्णुनूषाञ्चकृम ततः भुवि लिटि ऊर्णुनूषां बभूव ऊर्णुनूषां बभूवतुः ऊर्णुनूषां बभूवुः ऊर्णुनूषां बभूविथ ऊर्णुनूषां बभूवथुः ऊर्णुनूषां बभूव ऊर्णुनूषां बभूव ऊर्णुनूषां बभूविव ऊर्णुनूषां बभूविम असिलिटि ऊर्णुनूषामास ऊर्णुनूषामासतुः ऊर्णुनूषामासुः ऊर्णुनूषामासिथ ऊर्णुनूषामासथुः ऊर्णुनूषामास ऊर्णुनूषामास ऊर्णुनूषामासिव ऊर्णुनूषामासिम ततः आत्मनेपदपक्षे ऊर्णुनूषाञ्चक्रे ऊर्णुनूषाञ्चक्राते ऊर्णुनूषाञ्चक्रिरे ऊर्णुनूषाञ्चक्रिरे ऊर्णुनूषाञ्चक्राथे ऊर्णुनूषाञ्चक्रुड्भे ऊर्णुनूषाञ्चक्रे ऊर्णुनूषाञ्चक्रुवहे ऊर्णुनूषाञ्चक्रुमहे इति लिटि लुट आरभ्य रूपाणि इडभावपक्षे
वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिर्हृदिवन्तोऽष्टु यमानोऽप्यगुणो विभुर्विजयते तरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तिङन्ते सन् प्रकरणस्यास्य नवमः एषः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।